श्री गुरुभ्यो नमः हरिः ॐ। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। श्री वैशंपायन उवाच, श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः, युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। श्री युधिष्ठिर उवाच, किमेकं दैवतं लोके किं वाप्येकं परायणं, स्तुवन्तः कं कमर्चन्तः प्राप्नुर्जुर्मानवा शुभम्। को धर्मः सर्वधर्माणं भवतः परमो मतः, किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच, जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं, स्तुवन्नाम सहस्रेण पुरुषः सततोतितः, तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम्, ध्यायन् स्तुवनमस्यञ्च यजमानस्तमेव च, अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम्, लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं, लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः, यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चे नरः सदा। परमय्यो महत्तेजः, परमय्यो महत्तपः, परमय्यो महद्ब्रह्म, परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं, दैवतं देवतानां च भूतानां यो अव्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादि युगागमे, यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते, विष्णो नाम सहस्रमे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनहं, ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ नमो भगवते वासुदेवाय, ॐ विश्वाय नमः। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः, भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः, भूतात्मा परमात्मा च मुक्तानं परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च, योगो योगविधाम्नेता प्रधानपुरुषेश्वरः, नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमान्। सर्वः शर्वः शिवः स्थाणुर्भूताधिर्निधिरव्ययः, सम्भवो भावनो वर्ता प्रभः प्रभुरीश्वरः। स्वयंभूशम्भुरादित्यः पुष्कराक्षो महास्वनः, अनादिनिधनो दाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः, विश्वकर्मा मनस्त्वष्टा स्थविष्टस्थविरोद्रुवः। अग्रायः शाश्वता कृष्णो लोहिताक्षः प्रतर्दनः, प्रभूतस्त्रिककुब्धामा पवित्रं मङ्गलं परम्। ईशानप्राणधप्राणो ज्येष्ठा श्रेष्ठ प्रजापतिः, हिरण्यगर्भभूगर्भो माधवो मधुसूदन। ईश्वरो विक्रमीदन्वी मेधाविविक्रमक्रमः, अनुत्तमो दुरादर्शः कृतज्ञकृतिरात्मवान्। सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः, अहसंमत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतम्, वृषा कपिरमेयात्मा सर्वयोगविनिस्तृतः। वसुर्वसुमनाः सत्या समात्मा संहितः समः, अमोघः पुण्डरीकाक्षो वृषकर्म वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनि सुशिष्यवाः, अमृता शाश्वतस्ताणुर्वरारोहो महातपाम्। सर्वगा सर्वविद्वानुर्विश्वक्सेनो जनार्दनः, वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः, चतुरात्मचतुर्व्यूहः चतुर्धंष्टश्चतुर्भुजः। ब्राजिष्णुर्भोजनं वक्ता सहिष्णुजगदादिजः, अनघो विजयो जेता विश्वयोनिः पुनर्वसुः।
उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मनियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोसाहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देशवपुः श्रीमन् अमेयात्ममहदृक् महेश्वासो बहिर्भर्ता श्रीनिवासः सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो अंसः सुपर्णभुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभ प्रजापतिः अमृत्युः सर्वदिक्सिंहा सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो दामा सत्यः सत्यपराक्रमः निमिषो अनिमिषः सृग्वी वाचस्पतिरुदारदीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ध विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृतः संप्रवर्धनः अहसंवर्तको वैनी अनिलोदरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नु नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टाशिष्टकुच्चिचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः ऋषाहि ऋषभो विष्णु ऋषपर्वर्षोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो धुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपबृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजोद्युतितरः प्रकाशात्मप्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशो भास्करद्युतिः अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनपावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगातियुगावर्तो नैकमायो महाशनः अदृश्यो अव्यक्तरूपश्च सहस्रजित् अनन्तजित् युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो अव्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषोरुषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपं निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनम् वासुदेव बृहद्भानु आदिदेवपुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महार्दिरुद्धो रुद्धात्मा महाक्षोगरुडध्वजः अतुलः शरभो भीमः समयज्ञो अविर्हरिः सर्वलक्षणलक्षोण्यो लक्ष्मीवान् सिमितिञ्जयः वीक्षरोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवारमिताशनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायव्यवस्थानः संस्थानः स्थानदोद्रुवः परर्दिर्परमस्पष्टा तुष्टा पुष्टा शुभेक्षणः रामो विराम विरजो मार्गो नेयनयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदप्रणवप्रतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदक्षजः ऋतुः सुदर्शनः काला परमेष्टिः परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारहस्तावरहस्ताणुः प्रमाणं बीजमौल्यहम् अर्थो अनर्थो महाकोशो महाभोगो महादनः अनिर्विण्णः स्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञहिज्यो महेजच्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्
मनोहरोजित क्रोधो वीर बाहुर्विदारणहम् स्वापनासोशो व्यापी नैकात्मनैककर्मकत् वत्सरो वत्सलो वत्सी रत्नगर्भोधनेश्वरहम् धर्मगुप्धर्मगुप्धर्मी सदसक्षरमक्षरम् अविज्ञात सहस्रांशुर्विधाता कुतलक्षणम् गभस्तिनेमिः सत्त्वस्थः सिंहोभूतमहेश्वरः आदिदेव महादेवो देवेशो देवपृद्गुरुः उत्तरो गोपतिर्गुप्ता ज्ञानगम्यः पुरातनहम् शरीरभूतभृद्भक्ता कपीन्द्रो भूरिदक्षिणहम् सोमपो अमृतपासो महापुरजित्पुरुषोत्तमम् विनयो जयः सत्यसन्धो दाशारः सत्त्वतम् पतिः जीवो विनियता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारः स्वाभव्योजितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मत्रिविक्रमः महर्षिर्कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशादक्षो महाशृङ्गः कृतान्तकृतुम् महावराहो गोविन्दः सुषेणा कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदाः स्वाङ्गजिता कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्ठुर्गतिसत्तमम् सुदन्वाकण्डपरशुधारिणो त्रिविणप्रदः दिवी स्पृक्सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिसामा सामगः सामा निर्वाणं वेषजं विशक् संन्यासकुचमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदासष्टा कुमुदा कुवलेशयः गोहितो गोपतिर्गोप्ता ऋषभाक्षऋषप्रियः अनिवर्ति निवृतात्मा संक्षेप्ता क्षेमकुच्चिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतं वरहम् श्रीदः शीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयहम् स्वक्षः स्वङ्गः शतानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मविधेयात्मा सत्कीर्ति चिन्न संशयः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकाशोकनाशनम् अर्चिष्मानर्चितः कुम्भो विशुद्धात्मविशोधनहम् अनिरुद्धो अप्रतिरतः प्रद्युम्नो अमितविक्रमाम् कालनेमिनिः वीरः शौरी शूरजनेश्वरहम् त्रिलोकात्मा त्रिलोकेशः केशवा केशिः हरिः कामदेवः कामपालः कामेकान्तः कृतागमः अनिर्देशवपुर्विष्णुर्वीरो वीरो अनन्तधनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्ज्वा महायज्ञो महाविः स्तव्यः तव प्रियः स्तोत्रं स्तुतिस्तोतरणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयम् मनोजव तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूतिः सत्परायणः शूरसेनो यजसृष्टा सन्निवास सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोता अपराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमाम् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनेकः सवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सल सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो कृताशीरशरश्चल अमानीमानधो मान्यो लोकस्वामित्रिलोकदृक् सुमेधामेधोदन्यः सत्यमेधदरादरः तेजो ऋषो द्युतितरः सर्वशस्त्रमृतं वरहम् प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजहम् चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः
चतुरात्मा चतुर्भावा चतुर्वेद विदेकपात् समावर्तो अनिरुत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावास दुरारिह शुभांगलोकसारंगः सुतं तुस्तन्तुवर्धनम् इन्द्रकर्मा महाकर्मा कृतकर्म कृतागमः उद्भव सुंदरो सुंदो रत्ननाभा सुलोचनः अर्को वाजसनः शुंगि जयन्तः सर्वविज्ञयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभात् सुव्रतः सिद्धः शत्रुजच्छत्रुतापनः निग्रोधो दुम्बरोश्च्वता चाणुरान्ध्रनिषोदनः सहस्रार्ची सप्तजिह्वाः सप्तेदाः सप्तवाहनः अमूर्तिरनगो अचिन्त्यो भयकृद्भयनाशनः अणुद्बृहत्कृशः स्थूलो गुणभुर्निर्गुणो महम् अदृता स्वदृता स्वास्या प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमहम् अपराजित सर्वसहो नियन्ता नियमोऽयमहम् सत्त्ववां सात्विका सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियारोरः प्रियकृत्प्रीतिवर्धनम् विहाय सगतिर्ज्योतिः सुरचित् उत विद्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनम् अनन्तो उत भुग्भोक्ता सुखदो नैकजोग्रजहम् अनिर्विण्ण सदामर्षि लोकदिष्टारमद्भुतहम् सना सनातनतमः कपिल कपिरव्ययहम् स्वस्तिदा स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणहम् अरोद्रः कुण्डले चक्री विक्रमोचित शासनहम् शब्दातिगः शब्दसः शिशिरः शर्वरीकरहम् अक्रूरः पेशलो दक्षो दक्षिणाक्षविणम्वरहम् विद्वत्तमो वीतमयः पुण्यश्रवणकीर्तनम् उत्थारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनहम् वीरः रक्षणो सन्तो जीवनापर्यवस्थिता अनन्तरूपो अनन्तशीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्याधिशो दिशः अनाधिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयोदाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदप्रणवप्पणः प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्थरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनम् यज्ञभृद्यज्ञकृद्यग्नी यज्ञभुग्यज्ञसाधनहम् यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैकानः सामगायनहम् देवकी नन्दना षष्टाखिदीशा पापनाशनहम् शङ्खबृन्दन्दकी चक्री शाङ्गदन्वगदाधरहम् रताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणदयोम् नम इति सर्वप्रहरणायुधोम् नम इति सर्वप्रहरणायुधोम् नम इतीदं कीर्तने यस्य केशवस्य महात्मनहम् नाम्नां सहस्रं दिव्यनामशेषेण प्रकीर्तितम् यदिदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रे अचमानवहम् वेदान्तगो ब्राह्मणा स्यात् क्षत्रियो विजयी भवेत् वैश्योदन समृद्ध स्यात् शूद्रसुखमवाप्नुयात् धर्मार्थे प्राप्नुय धर्मा अर्थार्थे चार्थवाप्नुयात् कामानवाप्नुयात् कामे प्रजार्थे चाप्नुयात् प्रजाम् भक्तिमान् यः सदोत्ताय शुचि सद्गतमानसम् सहस्रं वासुदेवस्यां नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्त्योत्तरुत्तमम् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्त्योत्तरुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति
भवत्य रोगो द्युतिमान बलरूप गुणान्वितहम् रोगार्थो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयात् मुच्येत भीतस्तु मुच्येतापन्न आपदहम् दुर्गाण्यति तरत्याशु पुरुष पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाशयो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवं मदीयानः श्रद्धा भक्ति समन्वितहम् युज्येतात्मा सुखं शांति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न चमात्सर्यं न लोभो न शुभामतिः भवन्ति कुतपुण्यानां भक्तानां पुरुषोत्तमे द्योतचन्द्रार्का नक्षत्राकं दिशोर्भूर्महोदधिः वासुदेवस्य वीरेण विद्रुतानि महात्मनहं ससुरासुरगन्धर्वं स यक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य स चराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजबलनृतिः वासुदेवात्मकानां क्षेत्रज्ञैव च इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलनृतिः वासुदेवात्मकानां क्षेत्रं क्षेत्रज्ञैव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युता ऋषयः पितरो देवा महाभूतानि दातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्याः शिल्पादिकर्म च वेदा शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशां त्रीन् लोकान्यव्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पट्येदिच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं नते यान्ति पराभवम् इति श्रीविष्णुसहस्रनामस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु कायेन वाचा मनसेन्द्रियेवान् बुद्ध्यात्मना वा अनुसृतस्वभावाम् करोति यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीराघवेन्द्रतीर्थगुरुवन्तर्गतः भारतीरमणमुख्यप्राणान्तर्गतः श्रीलक्ष्मीवेङ्कटेश्वरप्रियतां श्रीकृष्णार्पणमस्तु ॐ विष्णुसहस्रनाम वैशंपायन उवाचदिन्द प्रारंभ आगते युधिष्ठिर प्रश्ने केळ्ताने भीष्मरु परमात्मन महिमे ನಾಮವನ್ನು ತಿಳಿದು ಅವರಿಗೆ ತಿಳಿಯಪಡಿಸುತ್ತಾರೆ. ವಿಷ್ಣುವಿನ ರೂಪ ನಾಮ ಪ್ರಾರಂಭವಾಗುವುದು ವಿಶ್ವಂ ವಿಷ್ಣು ಷಟ್ಕಾರೋ. ದಿನನಿತ್ಯ ಒಮ್ಮೆಯಾದರೂ ಪಠಿಸುವುದನ್ನು ಬಿಡಬೇಡಿ. ಎಲ್ಲ ರೀತಿಯ ಸಮಸ್ಯೆಗಳು ಸಂಪೂರ್ಣ ದೂರವಾಗುತ್ತದೆ, ಮನಸ್ಸಿಗೆ ಶಾಂತಿ ಲಭಿಸುತ್ತದೆ. ಏನಾದರೂ ಪಾರಾಯಣದಲ್ಲಿ ದೋಷ ಕಂಡು ಬಂದರೆ ದಯವಿಟ್ಟು ಕ್ಷಮಿಸಿ. ಶ್ರೀಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು.